प्रणमयं शिरसा देव गौरीपुत्रं विनायक भक्ता वा स्मरे नित्य मायुष्कामार्थसिद्धे प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकम् तृतीयं कृष्णपिङ्गा गजवक्त्रं गजवत्रं चतुर्थग लम्बोदरं पञ्चमं च खष्टं विघटमेव च सप्तम् विघ्नराजेन्द्र धूम्रवर्णं तथा इष्टम नवं भारचन्द्रं च दशं तु विनायक एकादशं गणपते द्वादशं तु गजानन द्वादशैतानि नामानि त्रिसन्धेया पठत्नरा न च विघ्नभयं तस्य सर्वसिद्धिकरम्परा विद्यार्थी लभते विद्या धनार्थी लभते धना पुत्रारथे लभते पुत्र मोक्षार्थे लभते गते जपेद गणपतये स्तुत्रं फलविराम फलम लभे संगत सरेण सित्यं च लभते नत्र संशय अष्टाभु ब्रामहरे वश्य लिखितो या तस्य विद्या भविः सर्वा गणेशस्य प्रसादता ओ